गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गणनाथ सरस्वती रवि शुक्र बृहस्पति पञ्चैतान् संस्मरन् नित्यम् वेदवाणीं प्रवर्तये। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीवेदपुरुषाय नमः। बधाई श्री कुमारों ने जय श्री कृष्ण। आज आपणे धोरण 11 विषय पौरोहित्यम पाठ 7માનો ત્રીજો વિભાગ આપણે પાદુકાથી ભણવાનો છે। અસ્તિ યજમાનસ્તિ પાદુકે ગૃહીત્વા વ પાદુકાત્મા રાખીવાની અને શ્લોક પૂરું થાય ત્યારે માતાજીને પાદુકા અર્પણ કરવાની છે। नवरत्नयुते मयार्पिते कमनीये तपनीय पादुके सविलासमिदं पदद्वयं कृपया देवि तयोर्निधीयताम्। कृपया देवि तयोर्निधीयताम्। ओम भूर्भुवः स्वः श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मका जगदम्बा नवदुर्गा दिव्यै नमः। पादुकं समर्पयामि अवे केश पार्श संस्करणम। अवे केश अर्पण करवाना छे। तैयार चोटलो अवे माताजी ने अर्पण करवानो छे। बहुबीरकर धूपै सादरं धूपयित्वा भगवति तव केशान् कंकतैर्मार्जयित्वा सुरभिभिररविन्दै चम्पकैश्चार्जयित्वा जगति कनक सूत्रैर् द्यूतयन् वेष्टयामि। जगति कनक सूत्रैर् द्यूतयन् वेष्टयामि। ओम भूर्भुवः स्वः श्री महाकाले महालक्ष्मी महासरस्वती त्रिगुणात्मका जगदम्बा नवदुर्गा दिव्यै नमः। केशपाश संस्करणम समर्पयामि। अबे माताजी ने सौवीरांजनम એટલે કે સૂર્મ માતાજી ને અર્પણ કરવાનું આત્મા રાખવાનું। સૌવીરાંજનમિદમં ચાક્ષુષોસ્તે વિન્યસ્તં કનકશલાકયા મયાયાત तन्नूनं मलिनमपि त्वदाक्षि संगात् ब्रह्मेन्द्राद्यभिलषणीयतामियायम्। अम्भूर्वस्वः श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मका जगदम्बा नवदुर्गा दिव्यै नमः। सौवीरांजनम समर्पयामि। अलंकारा माताजी ने बधा अलंकारो आभूषणो माताजी ने अर्पण करवाना छे। सोना चांदी ना वगैरे आत्मा राखी श्लोक पूरो थाय त्यारे माताजी ने अर्पण करवाना। मंजीरान मंगलाष्टक देवो राग आ लग्न नी अंदर कन्या लग्न मंडप में पधारे त्यारे आ मंगलाष्टक जो राग थी ब्राह्मण बोलता हो। मंजीरान
બીજો શ્લોક પણ છે અલંકાર નો, તમ્મીલે તવ દેમિ હૈમ કુસુમાન ન્યાધાય ભાલ સ્થલે મુક્તારાજ વિરાજ હે મતિલકમ નાસા પુટે મૌક્તિકમ માતર મૌતિક જાલિકામ ચ કુચયો સર્વાંગુલે સૌર્મિકામ કટ્યામ કાંચન કિંકિણી વિનિદધે રત્નાવતમ સૌશ્રુતૌ રત્નાવસં તૌ શ્રુતૌ. હજી એક શ્લોક આપ્યો છે, કારણ કે ઘણા બધા અલંકારો હતા. કંદલ કંદલ દંશુ કિરીટ મનાર્ગમ. જય જય હનુમાન ગુસાઈ. હનુમાન ચાલીસા જેવો વાત છે. કંદલ દંશુ કિરીટ મનાર્ગમ કંકણ કુંડલ નુપુરહારમ અંગદ મંગુલે ભૂષણમંબમ સ્વીકુરુ દેવી પુરાધિનિવાસે સ્વીકુરુ દેવી પુરાધિનિવાસે ભૂર્ભુવઃસ્વાહમ. મહાકાલી મહાલક્ષ્મી મહાસરસ્વતી ત્રિગુણાત્મકા જગદંબાનુ દુર્ગા દેવી નમઃ. અલંકારાન સમર્પયામિ. ઘણા બધા અલંકારો માતાજીને સોના ચાંદી અર્પણ કરવા જોઈએ. હવે અષ્ટગંધ, અષ્ટગંધ ભગવાન પર પધરાવવાનો, ચાંદો કરવાનો, માતાજી અષ્ટગંધ નો તિલક લગાવવાનો. યજમાનસ્તે ગંધમ ગૃહીત્વા પ્રત્યંગમ પરિમાર્જયામિ શુચિનામ વસ્ત્રેણ સંપ્રોક્ષણમ કુર્વે કેશકલાપમાયતતરમ ધૂપોત્તમૈર્ધૂપિતમ કાશ્મીરૈરગરુદ્રવૈર મલયજૈ સંઘર્ષ્ય સંપાદિતમ ભક્તત્રાણ પરે મુકુંદ ગૃહિણી શ્રીચંદનમ ગૃહ્યતામ. અંભૂર્વસ્વ શ્રી મહાકાળી મહાલક્ષ્મી મહાસરસ્વતી ત્રિગુણાત્મકા જગદંબા દુર્ગા દેવ્યૈ નમઃ. ગંધમ સમર્પયામિ. હવે કુંકુમ માતાજી છે એટલે કંકુનો પણ ચાંદો કરવો જોઈએ. યજમાનસ્તે કુંકુમ ગૃહીતવાન માતર્વાળતલે તવાતિ વિમલે કાશ્મીર કાસ્તોરિકાં કર્પૂરાં ગર્ભિઃ કરોમિ તિલકમ દેહિંગરાગમ તતઃ વૃક્ષો જા દિશુ યક્ષ કાંડમરસમ સિક્ત્વા ચ પુષ્પાવૃતે પાદૌ કુંકુમલૈર્પણાદિભિરહ સંપૂજયામિ ક્રમાં.
संपूजया मे क्रमात। चंदन नो बीजो श्लोक आप अस्तल सचतुरायुध जाले सस्ततरम मृगनाभि समेतम सद्गण सारसु कुंकुमेश्रम चंदन पंकमिदं च गृहाणं चंदन पंकमिदं च गृहाणं। ओम भूर्भुव स्वः श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका जगदम्बा नव दुर्गा देव्यै नमः। कुंकुमं समर्पयामि। माताजी ने चंदो कर्या पछी कज्जल आंजळ माताजी ने आंजवानु छे अर्पण करवानु छे। चांपेय कर्पूरक चंदनादिकैर् नाना विधैर्गन् तजयेषुवासितम् नेत्रांजनार्थाय हरिन्मणि प्रभम् श्रीचंडिके कुरु कज्जलम् शुभम् श्रीचंडिके कुरु कज्जलम् शुभम् कुरु कज्जलम् शुभम्। ओम भूर्भुवः स्वः श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका जगदम्बा नव दुर्गा देव्यै नमः। कज्जलम् समर्पयामि अक्षताः। हवे माताजी ने चोखा अर्पण करवा। अक्षत यजमानस्ते अक्षतान् गृहीतवान् रत्न क्षतेस्त्वां परिपूजयामि मुक्ता फलेर्वां रुचिरैरवेद्धये अखण्डितैर्देव्यवादिभिर्वां काश्मीरपङ्कां किततण्डुलैर्वां काश्मीर पंकांकितंडुलेर्वाम कितंडुलेर्वाम। ओम भूर्भुवः स्वः श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मका जगदम्बा नव दुर्गा देव्यै नमः। अक्षतां समर्पयामि अस्तरम्। माताजी ने अस्तर अर्पण करो सुगंधी अत्तर। जननी चंपक तैलमिदं पुरो मृगमदो यमयं पटवासकं सुरभिगंधमिदं च तसुसमं सपति सर्वमिदं परिगृह्यतम् सपति सर्वमिदं परिगृह्यतम्। ओम भूर्भुवः स्वः श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका जगदम्बा नव दुर्गा देव्यै नमः। अत्तरम् समर्पयामि। माताजी ने सिंदूरम् सिंदूर अर्पण करजो। यजमान हस्ते सिंदूरम गृहीतवान् श्रीमन्ते ते भगवति मया सादरम् न्यस्तमेतात् सिंदूरम् ते हृदय कमले हर्षवरसम् तनोतु बालादित्यद्युतिर्वसदाम् लोहितायस्य कांति अन्तार्ध्वान्तम् हरतु सततम् चेतसा चिन्तयामि अन्तार्ध्वान्तम् हरतु सततम् चेतसा चिन्तयामि। ओम भूर्भुवः स्वः
श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका जगदम्बा नव दुर्गा देवी नमः। सिंदूरम समर्पयामि, पुष्पाणि माताजी ने फूल अर्पण करवाना थे। यजमान हस्ते यजमान पुष्पाणि हस्ते गृहीतवा, यजमान आत्मा पुष्पराजु मंदार कुंद कर वेरल मंग पुष्पै त्वां देवी संततमहं परे पूजयामि। जाते च पापकुलचं पकपेतकादि नानाविधानि कुसुमानि च देवयामि। बीजो राग ठीक हुए। सेवंतिका बकुलजम मंदार कुंद कर वीरलवंग पुष्पये त्वं देवी संततमहं परिपूजयामि। जाते च पापकुलचं पककेतकादे नानाविधानि कुसुमां निचतेऽर्पयामि। ॐ भूर्भुवस्व श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका जगदम्बा नव दुर्गा देव्यै नमः। पुष्पाणि समर्पयामि, पुष्पमाला माताजी ने पुष्पमालिका अर्पण करवानी छे। फूलमाला पुष्पौ दीर्घ्योदयन्ते सतत परिचलत् कांतिर काकल्लोल जाले कांति कल्लोल जाले फरिदि। पुष्पौ दीर्घ्योदयन्ते सतत परिचलत् कांति कल्लोल जाले जाले अमलक कांति कल्लोल जाले कौरवाणा मज्जदंत कर्ण विमलता शोभिते त्रिवेणी मुक्ता पद्मरागैर् मदकतमणिभिर् निर्मिता दीप्यमानैः नित्यं हारत्रयत्वं भगवति कमले गृह्यतां कंठ मध्ये। नित्यं हारत्रयत्वं भगवति कमले गृह्यतां कंठ मध्ये। बीजो श्लोक छे। लब्ध विकास कदंब कजाति चंपक पंकज केतक युक्त फरी। लब्ध विकास कदंब कजाति चंपक पंकज केतक युक्त। लब्ध विकास कदम्बक जाति चंपक पंकज केतक युक्त। लब्ध विकास कदम्बक जाति चंपक पंकज केतक युक्त। पुष्पचयैर्मनसावचितैस्त्वम् अम्बपुरेषि भवामि भजामि अम्बपुरेषि भवानि भजामि। ॐ भूर्भुवस्वां श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका जगदम्बा नव दुर्गा देव्यै नमः। पुष्पमालिकां समर्पयामि। अबे अथांग पूजा, अबे माता जी ने अंग पूजाएगी। हस्ते गंध पात्रम गृहीत्वा दक्षिण हस्तेन अर्धे दाबात्मा गंध पात्र लेवन जमनात्मा फूल मा बोली अने गंध बदी जगह अंग मा लगाड़ जावन। ओम ब्रह्म दुर्गा नमः पादौ पूजयामि।
ह्रीं मंगलाय नमः गुल्फौ पूजयामि, ह्रीं भगवत्ये नमः जंघे पूजयामि, ह्रीं कौमार्ये नमः जानुनी पूजयामि, ह्रीं वागेश्वर्ये नमः ऊरु पूजयामि, ह्रीं वरदाय नमः कपिं पूजयामि, ह्रीं पद्मागर्भासिन्ये नमः स्तनौ पूजयामि। चोखा भद्रौ दजव ह्रीं महिषमर्दिन्ये नमः कंठं पूजयामि, ह्रीं उमासुताय नमः स्कन्धौ पूजयामि, ह्रीं इन्द्राण्ये नमः भुजौ पूजयामि, ह्रीं गौर्ये नमः हस्तौ पूजयामि, ह्रीं मोहवत्ये नमः मुखं पूजयामि, ह्रीं शिवाय नमः कर्णौ पूजयामि, ह्रीं अन्नपूर्णाय नमः नेत्रे पूजयामि, ह्रीं कमलाय नमः ललाटं पूजयामि। अवचलु ह्रीं देव्या दक्षिणे सिंहं पूजयामि, देवीना जमुनी बाजु सिंहिनी पूजे सिंहं पूजयामि, वामे महिषं पूजयामि, ओम ह्रीं महालक्ष्मी नमः सर्वांगं पूजयामि इति अंग पूजा। आ प्रमाण माता जी ने अंग पूजा पूरी थई, तो आज आ सातमो पाठ परिपूर्ण थयो। बधा ऋषि कुमारों ने जय श्री कृष्ण हरि ओम।